सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। केरले पूर्वं कश्चन नम्पूतिरिः स्वपत्न्या श्रीदेव्या सह वसति स्म। सः दरिद्रः चेदपि अतिथिसत्कारप्रियः। प्रतिदिनम् अतिथिभोजनानन्तरम् एव सः स्वयं भोजनं करोति स्म। यदि न कोऽपि अतिथिरूपेण तत्र आगच्छति तर्हि सः स्वयं बहिर्गत्वा कमपि पुरुषं भोजनार्थम् आनयति स्म। एषः तस्य स्वभावः आसीत्। किन्तु श्रीदेव्यै पत्युः स्वभावः न रोचते स्म। दारिद्र्यकारणतः परिवारजनानां भोजनार्थं यत्र कष्टं तत्र अतिथिसेवायां विशेषादरः किमर्थम् इति तस्याः चिन्तनम्। एकस्मिन् दिने नम्पूतिरिः 3 अतिथिभिः साकं गृहम् आगतवान्। नम्पूतिरिः श्रीदेवीम् आहूय, भद्रे पश्यतु, 3 अतिथयः आगतवन्तः सन्ति, तेभ्यः भोजनं ददातु, अहं स्नानार्थं गमिष्यामि इति उक्त्वा गतवान्। 3 अतिथयः तत्रैव उपविष्टवन्तः। तस्मिन् समये श्रीदेवी एवं चिन्तितवती, एवं प्रतिदिनम् अतिथिसत्कारः क्रियते चेत् गृहस्य नाशः निश्चितः एव। अतः मम पत्युः एतादृशस्य शीलस्य अन्त्यं कर्तुम् एषः एकः उत्तमावसरः इति। बहु समयः अतीतः। आगताः अतिथयः बुभुक्षिताः सन्तः उदरपीडाम् अनुभूतवन्तः। पाकशालातः पाकस्य सुगन्धः तु न आगतः। ते विषादेन तत्रैव उपविष्टवन्तः। तस्मिन् समये गृहस्य अन्तर्भागात् निम् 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 इति शब्दः श्रुतः। ते पाकशालां दृष्टवन्तः। तत्र यत् दृश्यम् आसीत् तत् दृष्ट्वा ते आश्चर्यचकिताः। पाकशालायां श्रीदेवी एकं मुसलं हस्तेन गृहीत्वा पूजयन्ती आसीत्। आश्चर्यचकिताः ते तां पृष्टवन्तः, आर्ये एतत् किं, भवती मुसलं किमर्थं पूजयति इति। तेषां प्रश्नं श्रुत्वा श्रीदेवी उक्तवती, मम पतिः प्रतिदिनम् अतिथिं भोजनार्थं गृहं प्रति आह्वयति। भोजनं दत्त्वा अनेन मुसलेन आगतवान् सर्वान् शिरसि प्रहृत्य हनिष्यति इति। गृहिण्याः वचनं श्रुत्वा भयेन ते सर्वे ततः झटिति पलायनं कृतवन्तः। यदा अतिथयः पलायनम् आरब्धवन्तः तदा नम्पूतिरिः स्नानं समाप्य गृहम् आगतवान्। धावतः अतिथीन् दृष्ट्वा नम्पूतिरिः पत्नीं श्रीदेवीं पृष्टवान्, किमर्थम् अतिथयः धावन्ति इति। सा पतिम् असत्यम् उक्तवती। मुसलः आवश्यकः इति ते उक्तवन्तः, किन्तु मया मुसलः न दत्तः इति। हन्ता, भवत्याः यद् कृतं तत् न उचितं, मुसलं ददातु, अहं तद् दत्त्वा शीघ्रम् आगमिष्यामि इति उक्त्वा नम्पूतिरिः मुसलं गृहीत्वा तान् अनुसरन् धावन् उच्चैः उक्तवान्, तिष्ठन्तु तिष्ठन्तु, दास्यामि दास्यामि। नम्पूतिरिवर्यस्य वाक्यं श्रुत्वा इतोपि अधिकं भयं प्राप्यते। सः अस्मान् निश्चयेन मुसलेन मारिष्यति, अतः एव मुसलं गृहीत्वा अनुधावन् अस्ति इति मत्वा प्राणरक्षणार्थं शीघ्रं धावितवन्तः। एतस्याः घटनायाः अनन्तरं न कोऽपि अतिथिः नम्पूतिरेः गृहं प्रति भोजनार्थम् आगतवान्।